श्रीरामरक्षास्तोत्रं श्रीरामपत्नी जनकस्य पुत्री सीताङ्गना सुन्दर कोमलाङ्गी श्रीरामपत्नी जनकस्य पुत्री सीताङ्गना सुन्दर कोमलाङ्गी भूगर्भजाता भुवनैकमाता भूगर्भजाता भुवनैकमाता वधूः वराभ्यां वरदा भवन्तुभ्यां वरदा भवन्तु ॐ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकृषि श्री सीताचंद्रो देंवता अनषुंद सीताशक्ति हनुमी जपे राम्क्षास्त्री राम विनियोग्या ध्यादाजा ध्रुतशरधनुषंबद्मास्थम पीत वावसानम नवकमल स्पर्दी नेत्र प्रसन्नम वामाङ्कारूढसीतामुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामकुटमण्डितं सासितु न चरान्तकं स्वलीलया जगत्रातुमाविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदाम् शिरो मे राघव पा पाल दशरथात्मज कौसल्येयो दृशो पा विश्वाती घाण पाखत्र मुखम सौमेत्रिवत्सल जिह्वां विद्या निधि पा कंठम भरत वंद स्को दिव्यायुद् पा भुजौ करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु सक्तिनी हनुमत्प्रभुः ऊरू पातु रक्षः कुलविनाशकृत् जानुनी कृत्पातु जङ्घे दशमुखान्तकः पादोंभीषणश्रीद रामखिल वपु एताबलोपेता राम सुकृति पठेत सचिरा सुखी पुत्री विजयी विनयी भवताल भूतल व्योमचारिण्श्मिण न द्रष्टुम शक्तास्ते रक्षित रामेति राम भद्रेति राम चंद्रेति वास्मरन नरो न लिप्यते पापैर्भुक्ति मुक्ति विंदते जगज्जैत्रैकमंत्रेण राम नामनाभिरक्षितं धारयेत् तस्य करस्थाः वज्रपंजरनामेद यो राम कवचं स्मरेत अव्याहता लभते जय मंगल आदिष्टवान् यथा स्वप्ने राम रक्षा मां हर तथा लिखितवान् प्रातः प्रबुद्धो बुध कौशिक आरामः कल्पवृक्षाणां विराम सकलापदाम् अभिराम श्रीलोकानां राम श्रीमान्सनः श्री प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीलकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम। रक्षः कुलनिहन्तारौ त्राये तान्नो रघोत्तमौ आर्तसज्यधनुषा विशुस्पृशया भक्षया शुगनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतपति सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथान्नश्च रामः पातु लक्ष्मणः रामो दाशरथिशूरो लक्ष्मणानुचरो बली काकोत्सः पुरुषः पूर्णः कौसल्येयो रघोत्तमः नाना राक्षसवीरशूरनिधने धीरम् महानायकम् कौसल्यातनयम् पवित्रचरितं वन्देऽम्बुदश्यामलम् दैत्यानां नाशनार्थं करधृतधनुषं शिष्टरक्षार्थपाणिम् योगीनां मानसेन्दुमुखकमलदया बीक्षणम् भक्तबंधुम् वेदान्तवेद्यो येद्येश पुराणपुरुषोत्तमः जानकीवल्लभा श्रीमान् प्रमीय पराक्रमाहं इत्येदानि जपेनित्यं मतभक्तश्रद्धायानविद्या अश्वमेधाधिकं पुन्यम् सम्प्राप्नोति न संशयः रामम् दूर्वादलश्यामम् पद्माक्षम् पीतवाससं स्तुवन्ति नामभिर्दिव्यैर्न संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकोत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथदनयं श्यामलं शान्तमूर्तिम् वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम रामभरताग्रज राम राम श्रीराम रामरणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं राम सर्वस्वी दयालुः नान्यं जाने नैव जाने न जाने लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमोख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानाम् आर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमने सदा विजयते रामं रमेशं भजे रामेणाभिहदा निशाचरचमो रामाय तस्मै नमः रामन्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामोद्धरम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनामदत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनामदतुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे, रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने इति श्रीबुधकौशिकमुनिरचितं श्रीराम रक्षास्तोत्रम्